देवतां पथिरक्षय एलप्रिदायभ्युदः ये तीर्थानि प्रचरन्ते श्रीकामन्तो निसङ्गिनः य एतावन्तश्च भूयावं च सदिशो रुद्राहितस्थिरे तेषां सहस्रयोजने वदन्मानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याये गलिच्छे ये दिव्ये सामन्दं वातो वरसविष वस्तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशो देचीर्दशोर्द्वासेभ्यो नमस्ते तेयं विस्मो यश्च नोदिष्टितं भूत् ददामि ॐ यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकनिलबन्धनां मृत्योर्मोक्षीयमामितात् यो रुद्रो अग्नौ यो अप्सु यमोषधेषु यो रुद्रो विश्वाभुवनाभिवेश तस्मै रुद्राय नमोऽस्तु ये ते सहस्रमयुतं पासा मृत्यो वर्षाय हन्तवे तानयज्ञस्य मायया सर्वनवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां वृद्धिरसि रुद्रो मान् विशान्तकः तेनान्नेनाप्यागस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमस्तु धियस्विषु सुगन्धायो विश्वस्य चयति वेषदस्य यस्वामहेशो मनसाय रुद्रं नमो असुरन्दुवस्य अयं मे हस्तो भगवन् अयं मे भवत्तरः अयं मे विश्वदेशधोजरुं शिवादिवर्षणः ॐ शान्ति शान्ति शान्तिः ॐ अग्ना विष्णु सजोषसेमा वर्धन्तु भागिरः शृङ्गैर्वादेभ्यः वारश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे